என்னதான் பண்ணின்னு இருப்பீங்க உன்னோட படம் नमः ओम धूमकेतवे नमः ओम गणाध्यक्षाय नमः ओम बालचंद्राय नमः ओम विद्वानाय नमः ओम वक्रतुंडाय नमः ओम शोष्पकन्नाय नमः ओम हेरंबाय नमः ओम स्कंदपूर्वजाय नमः ओम कुमारदायकाय नमः महागणपतये नमः नानाविध परिमलपत्रपुष्पान् समर्पयामि वनस्पतिहेतुये नानाविधैः सुसंयुतं महागणपतये नमः धूपमाघ्रापयामि साक्षात् प्रत्यक्ष दर्शयामि धूपदीपानन्तरम् आचमनीयं समर्पयामि महागणपतये नमः अमृतोपहारं नैवेद्यं निवेदयामि पूजां समर्पयामि वक्रतुंड महाकाय सूर्यकोटि समप्रभ निर्विघ्नं कुरु मे देव सर्वकार्येषु सर्वदा वक्रतुंड महाकाय वक्रतुंड महाकाय सूर्यकोटि समप्रभ आरोग्यं समर्पयामि विघ्नेश विधिमार्ताण्ड इंद्रो उपेन्द्रवंदित नमो गणपति तुभ्यं ब्रह्माणां ब्रह्मणस्पति आत्मप्रदक्षिण नमस्कारान् समर्पयामि विनायकुడిని బాగా మనసులో ధ్యానం చేసుకోండి ఆనయా పూజ మహాగణపతయే నమః సుప్రీత సుబ్రహ్మణ్యో వరదో భవతు ఆనయా పూజ शुभे शोभन मुहूर्ते अद्य ब्रह्मणः विधीय पदार्थे संवत्सराणां मध्ये शोभकृतनाम संवत्सरे दक्षिणायने शरद ऋतौ हेमंत ऋतौ मार्गशिर मासे शुक्लपक्षे द्वितीयायां वासरः वासरस्तु गुरुवासरयुक्तायां मूला नक्षत्रयुक्तायां शुभनक्षत्र शुभयोग शुभकरण एवं गुणविशेषविशिष्टायां स्यां सवद्नु मम अस्माकं साहुकुटुम्बानां क्षेमस्थैर्यविजयाभिः सर्वपीडा परिहारार्थं सर्वाभीष्टफलसिद्ध्यर्थं उन्नत राजोद्योग प्राप्त्यर्थं आयुष्याभिवृद्ध्यर्थं आरोग्यदासिद्ध्यर्थं श्रीमहा भूमि विशेषेण करिष्ये ओम मंगलाय बुधाय च गुरुशुक्रशनिभ्यश्च राहवे केतवे नमः आदित्यादि नवग्रहदेवताभ्यो नमः इंद्रादि अष्टदिक्पालकदेवताभ्यो नमः आवाहनं समर्पयामि आसनं समर्पयामि पादयोः पाद्यं समर्पयामि हस्तयोः अर्घ्यं प्रणमाम्यहं यमं लोकबालकमावाहयामि स्तुमो निरुतिङ्गन्दोतरङ्गमकृदाश्रयं रक्तवर्णं पाशहस्तं रुद्रनेत्रभयङ्करं निरुतिं लोकबालकमावाहयामि नक्रवाहनमारूढं शुद्धाकलशधारणं पाशहस्तं दूसराभं वरुणं शिरसा नमः वरुणं लोकबालक जैन भवम हिरण्मयीन भवम लक्ष्मीन भवम सत्यपुष्टान भवम विभावरीन भवम आदित्यन भवम दित्यन भवम दीप्तान भवम वसुधान भवम वसुधारण्यन भवम कमलायन भवम कांतायन भवम कामाक्षीन भवम क्रोध संभवायन भवम अनुग्रहप्रदायन भवम बुद्धेन भवम देवीन भवम विष्णुवक्षस्थलस्थितान भवम विष्णुपत्नीन भवम प्रसन्नाक्षीन भवम नारायण समाश्रितान भवम दारिद्र्यध्वंसिन्येन भवम देव्येन भवम सर्वोपद्रववारिण्येन भवम नवदुर्गायन भवम महाकाल्येन भवम ब्रह्म विष्णु शिवात्माय भवम त्रिकाल ज्ञान संपन्नाय भवम भुवनेश्वर्येन भवम महालक्ष्मी देवताय महागोम वास्तुपुरुषाय महागोम नानाविध परिमल पत्रपुष्पाणि समर्पयामि धूपमाघ्रापयामि दीपं दर्शि नैवेद्यं पद्मनि पद्महस्ते पद्मालये पद्मकरायुधाक्षें विश्वप्रिये विष्णुमनोन्कूले त्वत्पादपद्मं वैधन्यधत्स्व व्यासा पद्मासनस्था विपुलघटिते पद्मपत्रायुधाक्षें गम्भीरावर्तनाभिस्तनभरणमिता शुभ्रवस्त्रोत्तरीय लक्ष्मीर्दिव्यैर्गजेन्द्रैर्मणिगणगच्छते स्नापिता हेमकुम्भैः नित्यं सा पद्महस्ता मम वसतु गृहे सर्वमाङ्गल्ययुक्तां श्रीलक्ष्मी वरलक्ष्मीश्च प्रसन्ना मम सर्वदा वास्तुपुरुष देवताभ्यो नमः वास्तुपुरुष नमस्तेस्तु भूषय्या अधिगत प्रभो मद्गृहे धनधान्यादि समृद्धिं कुरु मे सदा वास्तुपुरुषाय नमः वास्तुब्रह्मणे नमः नमस्कारान् समर्पयामि सर्वमंगल
मांगल्ये शिवे सर्वार्थसाधके शरण्ये त्र्यंबके गौरी नारायणे नमोस्तुते महादेव्यै नमः नमस्कारान् समर्पयामि सर्वोपचार पूजान् समर्पयामि अनया पूजा मण्डपावाहित सर्वाभ्यो देवताः सुप्रीता यमावीधा शोभमानं महीतु अथ श्रीकरं च बहुपुत्रं च लक्ष्मीं च कीर्तिं दधातु तथश्च लक्ष्मणकं सुभद्रं च वायुवेगात्तुरं च मत्तगजासनं च सुकृतारोमागणं सुकृतश्च पोषणं मासे मासे फलमादित्यानकं चंद्रकलां च बुधं च दीर्घाङ्गारकं च मङ्गलं च सुमङ्गलं च बुधं च दीर्घबुद्धिं च मन्त्री मन्त्री रहस्यं च शुक्रः सौख्यं च शनिः शान्तिश्च राहुराज्ञं च केतूनां व्यापाराभिवृद्धिः కీలపట్టు దగ్గర జగనన్న ఎంఐజీ తుడా లేఅవుట్ ఈరోజు భూమి పూజ చేసుకోవడం జరిగింది. నిజంగా చాలా హ్యాపీగా అనిపిస్తుంది. ఇక్కడ పరిసరాలు మీరు చూస్తే ఎంత అద్భుతంగా ఉంది. అలాగే తచ్చూర్ చెన్నై రోడ్డు, అలాగే ఎన్హెచ్ చెన్నై రేణిగుంట రోడ్డు మీకు దగ్గరలో, అంటే రోడ్డు మీదే ఈ యొక్క లేఅవుట్ ఉండటం అనేది మీరు గమనించాలి. 9 ఎకరాల్లో 91 ప్లాట్స్ని ఇక్కడ వేయటం జరుగుతుంది. అన్నీ కూడా ఈ ఆక్షన్ ద్వారా అందరూ పాల్గొని ఈ ప్లాట్స్ పొందొచ్చు. సో ఎవరైతే ఎంప్లాయీస్ ఉంటారో వారికి 10% రిజర్వ్ ఉంటుంది. అలాగే ఈ ఆక్షన్లో 20% ఈ ఎంప్లాయీస్కి ఎవరైతే ఉన్నారో గవర్నమెంట్ ఎంప్లాయీస్కి రిబేట్ కూడా ఉంటుంది. అంతేకాకుండా పెన్షనర్స్కి 5% రిబేట్ ఉండటం జరుగుతుంది. 4 ఇన్స్టాల్మెంట్స్లో ఎవరైనా కట్టుకోవచ్చు ఈ యాక్షన్లో. అలా కాకుండా ఒకేసారి కనుక కట్టుకొని తీసుకొని రిజిస్టర్ చేసుకుంటే మళ్ళీ 5% డిస్కౌంట్ ఉంటుంది. సో త్వరపడండి. ఏదైనా వివరాలు మీకు తెలియకపోతే తెలుసుకోవాలంటే www.tuda.in కీలపట్టు లేఅవుట్.